ହାଏ ଫ୍ରେଣ୍ଡ, ନମସ୍କାର, ଜୟ ଜଗନ୍ନାଥ। ମୁଁ ଝରଣା, ମୋ ଚ୍ୟାନେଲକୁ ଆପଣଙ୍କୁ ସ୍ୱାଗତ କରୁଛି ଦୀପୁ ପାଖି ଓଡ଼ିଆ ବ୍ଲଗକୁ। ଆଜି ଯେ ହେଉଛି ଗଣେଶ ଚତୁର୍ଥୀ, ଆପଣମାନଙ୍କୁ ସମସ୍ତଙ୍କୁ ମୋ ତରଫରୁ ଅଭିନନ୍ଦନ। ଚାଲନ୍ତୁ ଦେଖିବା ଆମ ଘରେ କେମିତି ଗଣେଶ ଚତୁର୍ଥୀ ହେଉଛି। ଘରେ ନୁହେଁ ତ ଆମ ଘର ପାଖରେ। ଭିଡ଼ିଓଟି ଆପଣମାନେ କଣ୍ଟିନ୍ୟୁ କରନ୍ତୁ, ଜାଣିପାରିବେ ଆମର କେମିତି ଗଣେଶ ଚତୁର୍ଥୀ ହେଉଛି। ନନା ଆସିଲେଣି ଏବେ, ସବୁ ପୂଜା ଆରମ୍ଭ, ପୂଜା ସାମଗ୍ରୀ ସବୁ ଗଲାଣି। ଚାଲନ୍ତୁ ଦେଖିବା ଗଣେଶ ଚତୁର୍ଥୀ କେମିତି ହେଉଛି। କେତେ ବର୍ଷ ପରେ ଏ ବର୍ଷ ଗଣେଶ ଚତୁର୍ଥୀ ହେଉଛି। ଚାଲନ୍ତୁ, ଭିଡ଼ିଓଟି ଆପଣମାନେ କଣ୍ଟିନ୍ୟୁ କରନ୍ତୁ, ଜାଣିପାରିବେ ଆମର ଘରେ କେମିତି ହେଉଛି ଚତୁର୍ଥୀ, ଗଣେଶ ପୂଜା ହେଉଛି। ଭିଡ଼ିଓଟି ଆପଣମାନେ କଣ୍ଟିନ୍ୟୁ କରନ୍ତୁ। ଭିଡ଼ିଓ କରିବ। ହାଇ ଗାଇସ୍, ଆଜି ହେଲା ଗଣେଶ ପୂଜା। ଇଏ ଆମର ଛୋଟୁ, ସିଏ ହେଉଛି ପାପୁନୁ, କର୍ତ୍ତା ହେଉଛି ମୋ ଭାଇ। କଦଳୀ ପତ୍ର। ଆସନଟା ନନା, ସେଟା ପଳେଇଲା ସାଡ଼କୁ, ଟିକେ ଆଡ଼କୁ ଟାଣି ଦିଅ। ଧରିବନି, ସେ ପଛ ଗୋଟେ ରଖ। ଆସନ ଆଣିଛି, ଦେଖନ୍ତୁ ଆସନଟା ଆଣିଛି। ଫ୍ୟାନ୍ଟା ଆଣିବା, ଫୁଲ ତମ ସାଇଡ୍ କରିଦିଅ। ସେଇ ଯୋଉ ପେପର ଢେରେ ଫୁଲ ରଖିଦିଅ। ଆଜି ଘଣ୍ଟା ମୁଁ ବଜେଇବି। ହଁ, ମୁଁ ବଜେଇବି। ଫୁଲ ବି ଟାଇଟ୍ରେ ଗୋଟେ। ମୁଁ ବଜେଇବି, ତୋ ଇଚ୍ଛା। ଏ ଫୁଲ ବି, ତସଲା ଫୁଲ ବି ପୁରେଇ ଦିଅ। ନା ଲେଖି ଜାଣିଛୁ। ମୁଁ ଘଣ୍ଟା ବଜେଇବି। ହ୍ୟାଲୋ ହ୍ୟାଲୋ। ଆଉ ଟିକେ ଭିତରୁ ପୁରେଇ ଦେଲ, ଆଉ ଟିକେ ଛାଡ଼। ଖରାପ ଲାଗିବ। ଏଇ କଲର ଆମେ ଯାଚିବୁ ଠାକୁରଙ୍କୁ। ଆଉ ଟିକେ ଭିତରୁ ଦେଇଦିଅ, ଏଟା ଟିକେ ଭିତରୁ ଦେଇଦିଅ। ହ୍ୟାଲୋ। विष्णु विष्णु शुक्लांबरं धरं विष्णु शशिवर्णं चतुर् ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। नैवेद्यपरित्याचमनीयं सदा, चन्दन विद्यपरित्याचमनीयं सदा। ଆଡ଼କୁ ଠିଆ ହୁଅ, ପୂଜା ହେଲେ ଆଉ ସାଡ଼କୁ ଟିକେ ଠିଆ ହେଇଯାଅ। ଆଡ଼କୁ ଆସ ଭାରି। व्यवहार विघ्न व्याळकुलाभिमान गरुड विघ्न पञ्चानन त्रासु। ତୁ ଦୂରରୁ ବସିଲୁ। ଖାଇବା କିଛି ନାହିଁ, ମାନେ କାଗଜ ଟିକେ ଖସି ଯାଇଛି, ଲାଗୁଛି ତ ଉପରେ। 8 ଦିନ ଆଗରୁ କଲେ ହବନି। ଆଗରୁ କରିଥିଲେ ବରଂ ସେ ଗୋଟେ କରିଦେଇ ପଳେଇଥାନ୍ତି। ହବନି କି ନା, କାହିଁକି କାହିଁକି ଚଳେଇ। ଦେବତାଭ୍ୟଃ ମାं ହ୍ରୀं ଶ୍ରୀं ଶ୍ରୀं ବଂ ସଃ ଓಂ ଗଣେଶ ସର୍ବ ଇନ୍ଦ୍ରାଣୀ। ॐ गणानन्दं गणपति कुमवामहे, प्रियानन्दं गृहपति कुमवामहे, निधिनन्दं निधिपति कुमवामहे, वसं गणपते नमः। गणपतिमावयामि। गणतत्रागच्छहस्राय भट। ॐ आवाहन संस्थापन सन्निध्यान सन्रोधन हृदय नमः श्री स्वाहा। शिक्षानुत्राभ्यस्त्राय भट। अवकुण्ठन धिन्मुद्रा महामुद्रा परम करणानि। ॐ सहस्र श्रीसाः पुरुष सहस्राक्ष सहस्रपात सौमुद। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। पूर्वस्व गणपतये पञ्चामृतेन स्नानमयामि। ॐ भूर्भुवस्व गणपतये आसनपदसं नमः। ॐ भूर्भुवस्व गणपतये पाद्यं नमः। हृदिगन्धं शिरसि माल्यपुष्पं दीपं स्वाहा, धूपं स्वाहा। ॐ धर्माय नमः, ज्ञानाय नमः, वैराग्याय नमः, श्रीजाय नमः। ॐ भूर्भुवस्व गणपतये नमो नमः। ॐ गणानन्दं गणपति गुवामहे, प्रियानन्दं देवति गुवामहे, निधिनन्दं निधिपति गुवामहे, वसं भूर्भुवस्व गणपत्यादि देवताभ्यो एषवनमिदं स्वाहा। समुद्रां गणाय स्वाहा, पानाय समानाय स्वाहा, नैवेद्यप्रत्याचमनीयं सदा, चन्दनैवेद्यप्रत्याचमनीयं सदा। लोकादमितं निष्णादता त्वं च धारयितं पवित्रं पवित्रं सुभरमिति पवित्रं पिचासनम्। ओम अप सर्वभूता जय भूता भूमिस्थिता जय भूता गुणकर्तारस्य संपुष्पा जय राक्षसस्य पिचासस्य बेतालस्य सरीसृपः पिचासस्य व्रजामि शरणहरि शङ्खचक्रगदापाणु द्वारिकार्यक्षित गोविन्द प्रणिकक्ष्य रक्ष्य मां शरणगतः। ओम विष्णु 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 अद्य पुण्यानि विशिष्ट भूप्रदेशे भाद्रमासे शुक्लपक्षे अद्य चतुर्थनाम तिथौ भृगुवासरे स्वातिनाम नक्षत्रे कर्कटराशि शिवास्करे कन्याराशि श्री चन्द्रमस्य यथास्थान वसुति भौमादि ग्रह जोगलग्न करणमूर्तकांशिकेषु एवं विधि विशद विशिष्टायं सुखपुण्यतिथौ नगस्य पत्र श्रीमश्री सदाशिव श्रवणस्य कश्यपादि समस्त भक्तवृन्दानं मनस कल्पित सिद्धिरतं आगामि शुभफल प्राप्तिर्थं विघ्न विनाशन गणेश पूजा होम संकल्पं करिष्ये। ତଳେ ଦେଇଦିଅ, ତଳେ ତଳେ ତଳେ। ଆଉ ମୁଣ୍ଡି ଦେଇଦିଅ। ହଁ, ଗୁଆଟା କାଢ଼ିଦିଅ, ଗୁଆଟା ପାତି ତଳେ ଗୋଟେ ଦେଇକି ପାତିରେ ତଳେ ଓଲଟା ପାତି ଦେଇଦିଅ। ଶୁଭଂ ଭବତୁ, ଶୁଭଂ ଭବତୁ, ଶୁଭାନି ଭବତୁ। ନମସ୍କାର କର। ଶୁଭଂ ଭବତୁ, ଶୁଭାନି ଭବତୁ। ଗୁଆଟା ଦେଲେ, ଗୁଆ ଗୁଆ ଗୁଆ। श्री विष्णु पापं पापकर्महं पापात्म संभवत्राहि मत्तं निकक्ष्य सर्व पाप हरि सर्व क्लेश हरि सर्व दुःख हरि। ओम तस्मै पुष्पं चन्दनस्य महापुण्यमविद्रं पापनाशनम् आपदहरति नित्यं लक्ष्मीरी वसति सर्वदा। ओम सर्वमङ्गलमाङ्गल्यं वरेण्यं वरदं शिवं नारायणं नमस्कृत्यं सर्वकर्माणि कारयेत्। नमस्कार करो। अभिव्यक्त्यर्थं सिद्धिरथं पूजिता सुरासुरै सर्वविघ्न विनाशाय गणाधिपतये नमः। वाणी हृदय गृवामहे वसमो स्वाहा। गणपतये ओम गणानन्दं गणपति वामहे प्रियानन्दं प्रियपति वामहे निधिनन्दं निधिपति वामहे वन्दं प्रियपति वामहे निधिपति वामहे वसमो स्वाहा। गणपतये ओम गणानन्दं गणपति वामहे प्रियानन्दं प्रियपति वामहे विचारविन्द्रं वज्रवज्रविन्द्रं हयां शक्रं स्वस्ति न भगवादातीन्द्रिय स्वाहा। ओम श्री सख्यमसख्य ओम दं दुर्गे भगवतमय स्वाहा। इदं मङ्गलादेव्यै नमो नमः। ओम क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा। राधाकृष्णाभ्याम ओम क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा। राधाकृष्णाभ्याम नमो नमः। ओम ब्रह्मण ब्रह्मण ब्रह्मसि स्वाहा। ब्रह्मणे ओम ब्रह्मण ब्रह्मण ब्रह्मसि जयतजन्य महाराजता स्वाहा। ब्रह्मणे ओम भूर्भुवः धियवरुदय स्वाहा। सावितव्यै ओम राम रामचंद्राय रामभद्राय भेद सर्वनाथाय नाथाय सीतयावते नमः स्वाहा। रामचंद्राय ओम राम रामचंद्राय रामभद्राय भेद सर्वनाथाय नाथाय सीतयावते नमः। ନନା କ'ଣ ଏମିତି ଝିଅ ଡଲାଟା? ଯା ଡାକୁନ ଯା। କ'ଣ କହିଲ? इदं गणपते ओम गणानन्दं गणपति गुवामहे प्रियानन्दं प्रियपति भवामहे निधिनन्दं निधिपति गुवामहे वसमो स्वाहा। ପାଣି ଇଏକୁ ପାଣି ଜାଣିଛୁ ସେ। ओम गणानन्दं गणपति गुवामहे प्रियानन्दं प्रियभवामहे निधिनन्दं निधिपति भवामहे वसमो स्वाहा। इदं गणपते ओम गणानन्दं गणपति गुवामहे प्रिय ओम गणानन्दं गणपति गुवामहे प्रियानन्दं प्रियपति भवामहे निधिनन्दं निधिपति गुवामहे वसमो स्वाहा। इदं गणपते ओम गणानन्दं गणपति भवामहे प्रियानन्दं प्रियपति भवामहे निधिनन्दं। निधिपति गोवामय समो स्वाहा। गणपतये ओम गणानन्दं गणपति वामहे प्रियानन्दं प्रियपति वामहे निधिनन्दं निधिपति गोवामहे समो स्वाहा। गणपतये ओम गणानन्दं गणपति वामहे प्रियानन्दं प्रियपति वामहे। ओम दिष्ट पुरुषी भयमे समवस्थितं यदि सख्यमसख्यहं तं दुर्गे भगवत् समय स्वाहा। ताडिदेव्य नमो नमः। ओम त्रयम्बकमजामय सुगन्धिं पुष्टिवर्धनमुर्वारुकं मा मंगलद्रव्य नमो नमः। ओम दिष्ट पुरुषी वासुदेवाय ओम नमो भगवते वासुदेवाय स्वाहा। वासुदेवाय ओम नमो भगवते वासुदेवाय स्वाहा। वासुदेवाय। हरे राम हरे राम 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 हरे हरे। आदिशेष अनंत शयन। ପାପୁନୁ ଆଗରୁ ଉଠିଲୁ ଗୌରಂ ପୁଅ। କରୁଣାବତାରಂ ସଂସାର ସାରಂ ଭୁଜଗେନ୍ଦ୍ରହାରಂ ସଦା ବସନ୍ତಂ ହୃଦୟାରବିନ୍ଦେ ଭବଂ ଭବାନୀ ସହିତଂ ନମାମି। ପୁଅ ବାବା କୁଆ ଗଲେ? ପୁର ପୁରେ ମନୋହରେଣ ସୁବର୍ଣ୍ଣ ପାତ୍ର ଶରସଂକେନ ରୁମ୍ କରିଥିଲି। ଭାଷା ସହସା ଗତେନ ନିରାଞ୍ଜନ ତେ ଭୁବି ଦର୍ଶୟାମି। ନିରାଞ୍ଜନ ସୁମଙ୍ଗଲ୍ୟಂ କର୍ପୂରେଣ ସମୋନିତಂ ଚନ୍ଦ୍ରାଗବନ ସଂଯୁକ୍ତಂ ଗଣେଶାୟ ନମାମି। ପାଣି କୋଉଠି ଥୁଆ, ସେଇଠି ସେଇଠି ଦେ। ଆଉ ଟିକେ ଦେଖି ଦେଖି ଖାଇବେ ନା। ମୁଁ ନେବିନି। ମାରିବେ କଣ ଲାଗିବ? ଦଉନୁ ଟିକେ, ଆଉ ଟିକେ ଦଉନୁ। ମୁଁ ସେପଟେ ଦେଇଦେବି। ହାଲୋ ସଇଲା। ହଁ ନନା ଆଉନ୍ତୁ ମୋ ପାଖକୁ, ହେଇଯା। ନନା ଆଉନ୍ତୁ ମୋ ପାଖକୁ, ପଳେଇ ଆସେ ଇଆଡ଼କୁ। ନନା ମୋ ପାଖକୁ ଆଉନ୍ତୁ, ଚନ୍ଦନ ଲଗେଇ ସୁନ୍ଦର, ମୁଁ କେବେ ଲଗେଇନି। ନନା ଭିତରକୁ ଯାଉନି। ଆକୁ ଆଗକୁ ଟାଣି ଦେ। ମୁଁ କଣ କରିବା, ଟେବୁଲ ହେଲେ ବାଜିବ। ପେପର ପକେଇଲା ବେଳକୁ ଠୋକିଲା ବାଟି। ଆଉ ସେ ଯିଏ ପକେଇବ ପକେଇବ, ଥାଉ। ଆଉ ତମେ କୁହ। ॐ विघ्नान्त निवारणैकतरणी विघ्नाटवीर्हव्यवा विघ्नाव्यालकुलाभिमानगरुडो विघ्नेव पञ्चानन विघ्नातुङ्गगिरिप्रभेदनभवि विघ्नाम्बुधेरपारव विघ्न घन घन प्रसन्न पवन विघ्नेश्वर पातु मां। खरवं स्थूलतनु गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रसन्नमधुगन्धलुब्धमधुप व्यलोलगण्डास्तरं दन्ताघातविदारितारिरुधिरैः सिन्धुराशोभाकरं वन्दे सरसुतां सुतं गणपति सिद्धिप्रदं कामदं। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव। लक्ष्मीपतेर्घ्रिजुग्मं स्मरामि। विघ्नेश्वराय वरदाय सुराप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। नमो गणेश विघ्नेश गिरिजानन्दनं प्रभु, मम विघ्नान्यन्त्रासु सर्वसिद्धिप्रदभव। ॐ भूर्भुवस्सः विघ्नविनाशन गणेशाय एष ध्यान पुष्पाञ्जलि समर्पयामि।